नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं पञ्चाशत्तमं दशकं वत्सासुरवधवर्णनं बकासुरवधवर्णनं च। तरलमधुकृद्वृन्दे वृन्दावनेऽथ मनोहरे पशुपशिशुभिः साकौ वत्सानुपालनलोलुपः हलधरसको देव श्रीमन्विचेरितधारयन् गवलमुरळीवेत्रं नेत्राभिरामतनुद्युतिः विहितजगति रक्षल्लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वौ वृन्दावने त्वयि पावने। किमिव न बभौ सम्पत् सम्पूरितं तरुवल्लरी सलिलधरणी गोत्र क्षेत्रादिकं कमलापते। विलसदुलपे कान्तारान्ते समीरनशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरळीनादः सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यौ वत्साकृतिं त्वमुदैक्षताः। रभसविलसत्पुच्छौ विच्चायतोऽस्य विलोकयन् किमपि बलितस्कन्दं रन्ध्रप्रतीक्षमुदीक्षितम् तमतचरणे बिभ्रद्विभ्रामयन् मुहुरुच्चकैः कुहचन महावृक्षे चिक्षिपितक्षतजीवितं निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतनजवक्षुन्न क्षोणीरुहक्षतकानने दिवि परिमिलद्बृन्दाः वृन्दारकाः कुसुमोत्करैः शिरसि भवतो हर्षाद् वर्षन्ति नाम तदा हरे। सुरभिलतमामूर्धन्यूर्ध्वङ्कुतः कुसुमावली निपतति तवेत्युक्तो बालैः सहेलमुदैरयः झटिति तनुतक्षेपेनोर्ध्वङ्गतस्तरुमण्डलात् कुसुमनिकरः सोऽयन् नूनं समेति शनैरिति क्वचन दिवसे भूयस्तरे परुषातपे तपनतनया पातः पातुं गता भवदादयः चलितगरुतं प्रेक्षां मासुर्बकं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरम् पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः स किल निगिलानग्ने प्रज्ञं पुनर्धृतमुद्वमन् तलयितुमगात्रोट्याः कोट्या तदा तु भवान् विभो खलजनभिता सञ्चुप्रगृह्य ददारतं सपदि सहजां संद्रष्टुं वामृतां खलु पूतनाम् अनुजमगनमभ्यग्रे गत्वा प्रतीक्षितुमेव वा शमणनिलयैयाते तस्मिन् बके सुमनो गणे किरति सुमनो वृन्दौ वृन्दावनाद् गृहमय्यथाः ललितमुरळीनादन्
दूरान्निशम्य वधूजनैः त्वरितमुपगम्यारारूढमोदमुदीक्षितः जनितजननी नन्दः समीरनमन्दिर प्रतितवसते शौरे दूरीकुरुष्व ममामयान् इति श्रीमन्नारायणीये वत्सासुरवधवर्णनं बकासुरवधवर्णनं चेति 50तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।